सोमनाथस्य मन्दिरं त्रोटितवान् तथापि त्वं मौनम् आसीत्। यः इष्टवान् सः लुण्ठितवान् तथापि त्वं तूष्णीम् आसीत्। सोढ्वा कष्टानि अद्य युवा त्वं तावत् पर्यन्तं गतवान्। यस्य अग्रे सङ्कटे स्वस्ति भविष्यत् कालः युष्माकं। महाकालप्रलययन्त्रस्य त्रिशूलं स्वीकृत्य हस्तेषु एकवारं तु वद मित्राणि, अयं देशः अस्माकम्, अयं देशः अस्माकं। सम्मानित मंचः, परमादरणीयः अध्यक्ष महोदयः, निरक्षीर विवेकिनः निर्णायक महोदयः, भगीरथी जलेन सिंचित अस्याः भारतभूमेः तनावग्रस्तय कृते एकमात्र आशा मम प्रिय युवानः। अध्यक्ष महोदयः भाषणस्य विषय अस्ति यत् राष्ट्र संरक्षणे युवकानां भूमिका। महोदयः, राष्ट्र संरक्षणे युवकानां भूमिका स्पष्टीकरणात् पूर्वम् अहं युवा इति शब्दस्य अर्थं स्पष्टीकरणं सम्यक् चिन्तयामि। युवा इति शब्दं यदि वयं विपरीतक्रमेण पठामः चेत् शब्दः भवति वायुः। वायुः यदि नियन्त्रितक्रमे सम्यक् रूपेण चलति चेत् पवनतन्त्ररूपेण विश्वस्य शक्तिरूपेण ज्ञायते। किन्तु एषः एव वायुः यदि झञ्झावातरूपेण अनियन्त्रितः भवति चेत् विश्वस्य विनाशस्य कारणं भवति। महोदयः, अद्य अस्माकं भारतदेशे 62% जनाः 15 वर्षतः 59 वर्षदेशीयाः सन्ति। पुनश्च 54% जनाः तु 25 वर्षतः न्यूनाः सन्ति। एतस्य स्पष्टं सङ्केतम् अस्ति यत् आर्यावर्त इति देशस्य एकः स्वर्णिम भविष्यः एतेषां प्रतीक्षां कुर्वन् अस्ति। महोदयः, अद्य यदि वयं समाजस्य तुलना उद्यानेन सह कुर्मः चेत् नवयुवकः एतस्य उद्यानस्य एकं सुन्दरं पुष्पम् अस्ति। महोदयः, राष्ट्रसंरक्षणार्थं युवकानां मनसि कर्तव्यपरायणता, आत्मविश्वासः, दृढनिश्चयं च आवश्यकं वर्तते। किम् एकः एव जनः राष्ट्रस्य निर्माणाय योगदानं दातुं शक्नोति? वः एकः एव जनः तस्य उन्नतये विघ्नं दातुं शक्नोति। विवेकानन्दः बालानां विषये, युवकानां विषये उक्तवान् यत् यूनः गतदिवसात् संस्मरणं स्वीकुर्युः, अद्यतनस्य उपरि कार्यं कुर्वन्तु, पुनश्च स्वस्य कृते आशावान् भवतु। महोदयः, विवेकानन्दस्य एतस्य उदाहरणस्य अनुसरणं कुर्वन् अहं प्राचीनभारतस्य, मध्यभारतस्य, पुनश्च वर्तमानभारतस्य उदाहरणं ददामि। प्राचीनभारते यस्मिन् काले वयं वैदेशिकानां बन्धने बधिताः आसम्, तस्मिन् काले मेरा रंग दे बसंती चोला इति गीतं श्रुत्वा सहस्राधिकजनाः आगच्छन्ति स्म। जनानाम् एकं जनतन्त्रः भवति स्म। पुनश्च मध्यकाले अपि वयं 64, 65, 99 इति युद्धेषु युवकानां योगदानं दृष्टवन्तः। पुनश्च वर्तमानकालस्य युवकानां विषये वदामः चेत् वर्तमानकालस्य युवा चतुष्पथे अस्ति। सः न जानाति यत् केन मार्गेण गन्तव्यम्।
महोदयः आश्चर्यस्य वार्ता अस्ति यत् अद्यतन युवा स्वकीय जङ्गम दूरवाणी मध्ये फेस्बुक, वाट्सअप, इंस्टाग्राम माध्यमेन स्वकीय भावना इमोजी माध्यमेन प्रेषयति, पुनश्च प्रसन्नः भवति। एषा अस्ति अद्यतन युवा समाजस्य स्थितिः। महोदयः यदि युवा एवं भविष्यति तर्हि युवा एव एतस्य राष्ट्रस्य विनाशस्य कारणं भविष्यति। अद्य युवानां हस्ते रोजगारं नास्ति। तस्य कारणमस्ति यत् तेषां शिक्षानुरूपं कार्याणि न सन्ति। अद्य सर्वकारः यदि वाञ्छति चेत् उदाहरणार्थं जनगणना कार्यं शिक्षकानां स्थाने नवयुवकैः कारयितुं शक्नोति। तेन तत्र विद्यालयेषु शिक्षणकार्यं सम्यक् चलिष्यति। पुनश्च युवकाः जनगणनाकार्यं करिष्यन्ति। एवमेव यदि कदाचित् दीर्घ आयोजनं भवति, यथा कुम्भमेलापकः अस्ति, कुम्भमेलापके यदि आरक्षकैः सह तेषां सहयोगनिमित्तं युवकानां नियोजनं भवति चेत् तत्र सरलता भविष्यति। एतादृशानि बहूनि उदाहरणानि सन्ति। तानि सर्वकारः कर्तुं शक्नोति। यदि एतत् अनन्तरमपि युवा जागरूकः न भवति चेत् तस्य दुर्गतिः। महोदयः अद्य महिलानां युवा एतत् ज्ञास्यति चेत् सम्यक् भविष्यति यत् महिलानां पूजनस्य न, अपि तु एतेषां सम्मानस्य आवश्यकता अस्ति। जातिगत आरक्षणस्य आवश्यकता नास्ति, अपि तु सामाजिक सशक्तीकरणस्य आवश्यकता वर्तते समाजे। महोदय, स्वच्छ भारतं केवलं सर्वकारस्य दायित्वं नास्ति। स्वच्छ भारत इति दायित्वं भारतस्य प्रत्येकस्य जनस्य दायित्वं वर्तते। यः अस्मिन् देशे जीवनं निर्वापनं करोति तस्य प्रत्येकस्य नागरिकस्य दायित्वम् अस्ति इति यदा ते ज्ञास्यन्ति तदा अस्माकं देशः उन्नतिं प्राप्स्यति। अद्य एकः निर्धनः बालकः भोजनार्थं न, किन्तु यदि शिक्षार्थं, ज्ञानार्थं यदि राजकीय विद्यालयस्य द्वारे गच्छति चेत् अस्माकं देशस्य उन्नतिः भविष्यति। एवं महोदय लघु लघु प्रयासाः सन्ति। तद् वयं कुर्मः चेत् अस्माकं देशस्य प्रगतिः भविष्यति, उन्नतिः भविष्यति। महोदयः, यतोहि यदि वयं मार्गेण चलामः चेत् पर्वतः पादयोः व्यवधानं न करोति, पादयोः व्यवधानं करोति प्रस्तरखण्डम्। अतः अस्माभिः लघु लघु प्रयासं करणीयं, तेन अस्माकं देशः सम्यक् भवेत्। अन्तिमे अहं युवकानां कृते श्रीधर भास्कर वर्णेकर महोदयस्य गीतस्य पङ्क्तयः श्रावयित्वा विरमामि। चल चल पुरतो निदेहि चरणं, सदैव पुरतो निदेहि चरणं, विनैव यानं नगारोहणं, चल चल पुरतो निदेहि चरणं, सदैव पुरतो निदेहि चरणं। धन्यवादः।